हाँ, मंगलम वदामः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारंभं करिष्यामि सिद्धिर्भवतु मे सदा। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतंजलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सर्वेभ्यः प्रिया महोदया, कथमस्ति भवती? अहं सम्यक् अस्मि महोदय। अधुना नवरात्रेः आरम्भः जातः। नवरात्रेः आचरणस्य आरम्भः जातः। हाँ महोदय, परन्तु मम कॉल अस्ति। ओ एवं वा? अस्तु, तर्हि गते वर्गे वयम् अन्वयक्रमः दृष्टः अस्माभिः। तर्हि पश्यन्तु, अत्र के अंशाः सन्ति। चाटुश्लोकाः जाताः, अन्वयक्रमः अवशिष्टः किञ्चित्, अनन्तरं व्यावहारिकशब्दाः कृताः, कथा संपूर्णा करणीया। कथां स्वीकुर्मः वा अद्य? सुभाषितानि कृतानि, सुभाषितानि we've done this. व्याकरण अंशाः पुनरभ्यास परीक्षा स्वीकरणीया। We didn't complete अन्वय क्रम। हाँ, अन्वय क्रमः अवशिष्टः अस्ति। इतोपि किमपि अवशिष्टम् अस्ति वा? व्यावहारिक शब्दाः कृताः वा सर्वा? अस्तु, प्रथमम् अन्वयक्रमं स्वीकुर्मः। कस्मिन् पाठे? एकनिमेषः। संग्रहः अपि करणीयः। पदसंग्रहः अवशिष्टः। संग्रहः विषयः। एकनिमेष। अन्वयक्रमः कियत् पर्यन्तं पठितम् अस्माभिः स्मरन्ते वा? प्रथमपाठस्य अन्वयक्रमः तु कृतः खलु? आं महोदय। अनन्तरमपि केचन कृताः। एकनिमेषः। अनुवादपद्धति अपि न कुर्वन्ति। अनुवादपद्धतिः अस्ति, परञ्च अनुवादः तु वयं जानीमः खलु? द्वितीयपाठः। अस्तु, किञ्चित् पुनरभ्यासं कुर्मः। व्याकरण अंशाः, एक प्रथमं व्याकरण अंशाः सन्ति, तस्य पुनरभ्यासं कुर्मः। व्याकरण अंशाः, व्याकरणम् अंशाः। प्रथमं किं पठितम् अस्माभिः? प्रिया महोदय, व्याकरणम् अंशाः किमस्ति एतावत्पर्यन्तं? विशेष्य विशेषणं, विशेष विशेषणं भावः, पूरणप्रत्यय, विशेष विशेषणं एकनिमेषः। किमस्ति, कथमस्ति?
विशेष्य विशेषणं भावः। संधिः पूर्ण प्रत्यय, पूर्ण प्रत्यय यान्ताः शब्दाः। इतोपि संधिः, विधिलिङ्ग् लकारः, विधिलिङ्ग् लकारः, चिच्चन प्रयोग विधिलिङ्ग् लकारः, चिच्चन् प्रयोगः, क्षम्यताम्, चिच्चन् प्रयोगः, कर्मणि प्रयोगः कर्मणि प्रयोग चिच्चन् प्रयोगः, कर्मणि प्रयोगः। इतोपि ता प्रत्ययः प्रत्ययः भावे प्रत्ययः। अनु महोदय, भावे भावे प्रयोगः भावे प्रयोगः, शत्रु प्रत्यय शत्रु प्रत्ययः, शत्रु प्रत्ययः। इतोपि तव्यत् अनियर् तव्यत् अनियर्, तव्यत् अनियर्। किमपि अस्ति वा? अस्तु, तव्यत् अनियर् शत्रु भावे प्रयोग कर्मणि प्रयोगे, कर्मणि प्रयोगे के अंशाः अंतर्भूताः? अत्र लङ् लकारः, लङ् लकारः, लट् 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 लकारः, लङ् लकारः, लोट लकार लोट् लकारः, लट् लङ् लोट्। चिच्चन् प्रयोगः संधिः। पुनः संधिः, संधेः के अंशाः अंतर्भूताः? अत्र का संधिः? स्वरसन्धिः स्वर संधिः, अच् संधिः। तेषु पुनः तस्मिन् पुनः के अंशाः? गुण प्रथमं यण् संधिः, सवर्ण सन्धि यण् संधिः, सवर्ण दीर्घ संधि, सवर्ण गुणसन्धि संधि वृद्धि संधि यान्तावान्तादेश संधि गुण यान्तवान्त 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 वृद्धि संधि वृद्धि पूर्वरूप पूर्वरूप सन्धि पूर्वरूप। प्रकृति भावः अपि प्रकृति भाव अस्ति, पठिता वा न अहं न जानामि। न महोदय न प्रकृति इति चिन्तयामि न पठिता। प्रकृति भावः यण् सन्ति स्वर सवर्ण दीर्घ गुण यान्तवान् यन्तवान्त खलु? न महोदय यान्तवान्त यान्तवान्त। वृद्धि पूर्वरूप प्रकृति भावः, पूर्ण प्रत्ययान्तः विशेष विशेषणं भावः। अत्र सर्वं सर्वे स्मरन्ते वा? अत्र विशेषण विशेष भाव पूर्ण प्रत्ययान्त अत्र सर्वे जानन्ति खलु? प्रिया महोदय, सरस्वती महोदय, स्पष्टमस्ति वा? किञ्चित् पुनरभ्यासम् आवश्यकमस्ति वा? न महोदय, विशेष नास्ति। संधि सर्वे जानन्ति खलु? अत्र यण् संधि, यण् संधि कदा वर्तते? यणसन्धिः प्रथमपदस्य अन्तः अकार except that one
इकारः उकारः ऋकारः लृकारः अस्ति। द्वितीय पदस्य प्रारम्भ आद्यौ अन्य स्वराक्षरः अस्ति चेत् यणसन्धि सवर्ण नास्ति। इकारे अस्ति चेत् अकार अन्य अस्ति। देन् इकारः यकारः भवति। देन् द्वितीय पदस्य आद्यौ स्वर अक्षर योग भवति। उदाहरण इकारः पदान्ते अस्ति, अकारः द्वितीय पदस्य आद्यौ अस्ति चेत् देन् यो सन्धि या भवति। यकार योग आकारः या भवति। इकारात् परं यदि असवर्ण अच् अस्ति, इकारात् परं यदि असवर्ण अच् अस्ति तर्हि तस्य इकारस्य स्थाने यकारः भवति, पुनः उकारस्य स्थाने वकारः, ऋकारः स्थाने रकारः रेफः भवति। ऋकारः स्थाने लकारस्य स्थाने लकारः भवति। इति एकादेशः नास्ति, इति आदेशः अस्ति। नाम द्वयोः स्थाने न भवति, एकस्मिन्नेव स्थाने पूर्ववर्णस्य स्थाने एव आदेशः भवति। तत्र परिवर्तनं भवति। इकारस्य स्थाने वकारः भवति। इति यणसन्धि। सवर्ण दीर्घ सन्धि तु जानीमः। सवर्ण अस्ति चेत् तस्य दीर्घः भवति। द्वयोः स्थाने एकादेशः अस्ति, द्वयोः स्थाने सवर्ण भवति। गुण अस्ति चेत् गुण इत्युक्ते किं? गुणमध्ये किं भवति? आनन्द महोदय अस्ति वा वर्गे? आम्, अहमस्मि। महोदय, गुणसन्धि इत्युक्ते भवती वक्तुं शक्नोति वा? अहं कक्षामध्ये अस्मि। एवम्, अस्तु तर्हि इदानीं कोऽपि आगतवती। अस्तु, शृणोतु केवलम्। अस्तु। आम्, कार्तिक महोदय, गुणसन्धि कदा वर्तते? किञ्चित् अन्तर्जालस्य समस्या अस्ति, इदानीं वदिष्यामि। न शृणोति चेत् क्षम्यताम्। चिन्ता नास्ति, वदतु। गुणसन्धेः ओकार अकार पूर्वरूपे अकारः अस्ति, तत्र अनन्तरम् ओकारः अथवा ए ओ औ अस्ति चेत् तत्र गुणवर्णाः भविष्यति। तत्र इकारस्य स्थाने एकारः आगमिष्यति। तत्र महा प्लस ईशा महेशः भविष्यति। तत्र तदनन्तरं इकारस्य स्थाने उकारस्य स्थाने ऐकारः भविष्यति। उकारस्य स्थाने ओकारः भविष्यति। एकादेशः खलु? एकादेशः द्वयोः वर्णयोः स्थाने आदेशः भवति। आदेशः भविष्यति। गुणसन्धि। तर्हि पुनः एकवारं कः वदति? सुकन्या महोदय, भवती वदतु। गुणसन्धि कदा वर्तते? यदा पूर्ववर्णस्य स्थाने अकारः वा नो चेत् आकारः वा भवति, परवर्णस्य स्थाने इकारः उकारः ऋकारः लकारः वा भवति चेत् तदा गुणसन्धि भवितुम् अर्हति। तर्हि तेन किं भवति? गुणवर्णाः के गुणवर्णाः के सन्ति? अ ए ओ
अ ए ओ इति नामधेयमस्ति आम्। एतस्य समूहस्य नामधेयं गुण इति अस्ति तर्हि अकार इकारः अकारात् परम् इकारः अस्ति चेत् द्वयोः स्थाने एकारः आदेशः इकारः भवति। भवति। अकार उकारः अस्ति चेत् द्वयोः स्थाने ओकारः भवति। उकारः ओकारः भवति। तथैव अकारात् परं यदा ऋकारः अस्ति चेत् किं भवति? अर् अर् इति भवति। अर् भवति। अत्र वस्तुतः अ इति गुणः अस्ति। अ इति गुणः अस्ति। अत्र रेफः आगच्छति। अकारात् परं यदि लुकारः अस्ति चेत् अत्र किं भवति? अल् अल् इति भवति। अल् इति भवति। इति गुणसन्धि अस्ति। यान्तावान्तादेशः क वदति? जयप्रदा महोदय, यान्तावान्ता स्मरन्ति वा? भवती स्मरति वा? क्षम्यताम्, न स्मरति। कदा? प्रिया महोदय? ओह अस्तु अस्तु। अखिल महोदय भवती प्रयत्नं करोतु। स्वप्ना महोदय भवती करोतु। पूर्ण वर्ण ए ऐ ओ औ परवर्ण स्वर अस्ति चेत् किं भवति? ए becomes I av av yanta vanta yanta this is ekadasha. What is it you said? Not one change, but it's pratama akshara. किम एकादेश अस्ति वा आदेशः? एकादेश नास्ति, आदेशः अस्ति। उत्तमम्। अत्र वृद्धिसन्धिः अखिल महोदय, वृद्धिसन्धि कदा वर्तते? पूर्ववर्णस्य स्थाने आ भविष्यति चेत् परवर्णस्य स्थाने ए ऐ भविष्यति चेत् ऐ भविष्यति एकादेशः। ओ औ भविष्यति चेत् औ भविष्यति। यदि पूर्ववर्णस्य अन्ते अकारः अस्ति वा आकारः अस्ति, परवर्णस्य आदौ किमस्ति? ए अस्ति, ऐ चेत् किं भवति? ऐ भविष्यति। ऐ भवति। द्वयोः स्थाने ऐ भवति खलु? आम्, द्वयोः स्थाने एकादेशः भविष्यति। पुनः अकारः अकारात् परं यदा ओकारः औ अस्ति, द्वयोः स्थाने औ भविष्यति। औ भविष्यति। वस्तुतः अकारात् परं यदि एकारः अस्ति चेत् किं कः संधि प्राप्तः? गुणसन्धिः प्राप्तः। पण गुणसन्धिं बाधित्वा तत्र वृद्धिसन्धि भवति। गुणसन्धिं बाधित्वा तत्र वृद्धिसन्धि भवति। अकार एकारस्य स्थाने ऐकारः भवति। अकार एकार वा ऐकार, ओकार वा औकारस्य स्थाने औकारः भवति। पूर्वरूपसन्धि एकारः ओकारः तदनन्तरं ह्रस्व अकारः भविष्यति चेत् तद् अवग्रहचिह्नम् आगमिष्यति। अकारस्य लोपः भविष्यति, तस्मिन् स्थाने अवग्रहचिह्नम् आगमिष्यति। तस्मिन् स्थाने अवग्रहचिह्नः आगच्छति। अत्र एकारः ओकारः अपि भवति। एकारः ओकारः
पूर्वे ओकारः ओकार ये अथवा ओकारः ओकार एकादेशः भवति अत्र केवलं हा। पदान्ते एव भवितुम् अर्हति विकल्पेन विकल्पेन भवति। ओकारात् परम् अकारः अस्ति चेत् तत्र अकारस्य स्थाने अवग्रहचिह्नम् आगच्छति। ओकारस्य इत्युक्ते पूर्वरूपसन्धि भवति, यतोहि ओकारः पूर्वः अस्ति, अतः प्रकृतिभावः अनन्तरं पठामः, चिन्ता नास्ति। प्रकृतिभावः किमपि नास्ति, वस्तुतः तत्र सन्धिः प्राप्तः परञ्च न भवति इति प्रकृतिभावः। विधिलिङ्ग् लकारस्य गीता महोदय, विधिलिङ्ग् लकारस्य गीता महोदय अस्ति वा कक्षायाम्? आं महोदय। वदतु विधिलिङ्ग् लकारस्य विशेषः कः? कदा उपयुज्यामहे विधिलिङ्ग् लकारम्? क्रिया भवति वा न भवति स्पष्टं नास्ति चेत् विधिलिङ्ग् लकारस्य प्रयोगः भवति। तत्र संभावना अस्ति। यदा संभावना अस्ति तदा तत्र वस्तुतः विधिलिङ्ग् लकारे बहवः अंशाः सन्ति। आमन्त्रण, निमन्त्रण, संभावना, आज्ञा, विनन्ति, सर्वम् अस्ति वस्तुतः, परञ्च मुख्यतः तत्र संभावना इति रूपेण पश्यामः। संभावना रूपाणि कथं भवति महोदय? भूधातु स्वीकरोतु गीता महोदय। आम्। भवेत्, भवेतां, भवेयुः। भवेत्, भवेतां, भवेतां, भवेयुः, भवेयुः, अग्रे भवेः, भवेः, भवेत्थां, भवेतं, भवेत, अग्रे उत्तम पुरुषे भवेयं, भवेव, भवेम, भवेम। भवेम। स्वप्ना महोदय भवती स्वीकरोतु। गम धातु स्वीकरोतु। गच्छेत्, गच्छेत्, गच्छेतां, गच्छेयुः, गच्छेः, गच्छेतं, गच्छेत, गच्छेयं, गच्छेव, गच्छेम। गच्छेम। अत्र एकं वाक्यं करोतु गच्छेत् इति उपयुज्य। गच्छेत्। विधिलिङ्ग सः वनं गच्छेत्, सः वनं गच्छेत्, सः वनं गच्छेत्, ते वनं गच्छेयुः, ते वनं गच्छेयुः, अहं वनं गच्छेयं, गच्छेयं, वयं वनं गच्छेम। गच्छेम। अधुना आत्मनेपदी किमस्ति रूपं? वन्देत, वन्द इति स्वीकरोतु। वन्देत, वन्देत, वन्देयातां, वन्देरन्, वन्देथाः, वन्देयाथां, वन्देध्वम्।
वन्दे वन्देय वन्दे वहि वन्दे महि। उत्तमम्। अत्र केचन विशेषाः धातवः सन्ति, यथा आत्मनेपदी गृह गृह धातु स्वीकरोतु। गृह गृह धातु अधुना क्रू धातु स्वीकरोतु। करोति इति स्वीकरोतु। किं भवति कार्तिक महोदय? कुर्यात् कुर्याता कुर्यातां कुर्युः। अधुना उत्तम पुरुष वदतु। कुर्येम कुर्याम कुर्येव कुर्येम। कुर्येव सुकन्या महोदय, योग्यमस्ति वा एतत्? आं महोदय, कुर्याव कुर्याम। कुर्याव क्षम्यतां कुर्येम। कुर्याव वकारः पूर्णः अस्ति वा? वकार पूर्णवकारः अस्ति। कुर्याव कुर्याम। कुर्याव कुर्याम। अत्र इतोपि केचन विशेषाः सन्ति खलु। गृह्णीयात् गृह्णीयुः, गृह धातु अस्ति। गृह्णीयात् गृह्णीयुः। ज्ञा धातु अस्ति चेत् जानीयात् जानीयुः, जानीयात् जानीयुः। अनन्तरं श्रु धातु अस्ति चेत् शृणुयात् शृणुयुः। बालकः गीतं शृणुयात्, बालकाः गीतं शृणुयुः। विधिलिङ्ग् लकारः। राममूर्ति महोदय, स्वागतमस्ति। विधिलिङ्ग् लकारस्य प्रयोजनं कदा भवति? यदा मुख्यतः संभावना अस्ति तदा विधिलिङ्ग् लकारस्य प्रयोजनं भवति। यदा क्रिया भवेत् वा न भवेत्। क्रिया प्रायशः भविष्यति न भविष्यति न जानामि। प्रायः भवेत् इति अस्ति। कार्यकर्तारः संस्कृतकार्यं कुर्युः कुर्युः। ते प्रायशः करिष्यन्ति। प्रायशः विधिलिङ्ग् लकारस्य। आशीर्लिङ्ग् अपि समानमेव महोदय। समानमेव अस्ति। तत्र आशीर्लिङ्ग् मध्ये विशेषतः आशीर्वचनानि सन्ति। इत्युक्ते आशीर्वादः धातोः विविधा भवति वा? भिन्ना रूपं भिन्नं भवति तत्र। शुभं भवतु। शुभं भवतु। शुभं भूयात्। ब्रूयात्। शुभं ब्रूयात्। भूयात्। सद्गति भूयात्। आशीर्लिङ्ग् इत्युक्ते तथा सद् भूयात्। अखिल महोदय, एकं वाक्यं करोतु विधिलिङ्ग् लकारस्य। बालकः पाठं पठेत्। बालकः पाठं पठेत्। बालकाः पाठं पठेयुः। पठेयुः। अहं पाठं पठेयम्। वयं पाठं पठेम। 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 उत्तमम्। अस्तु। अग्रे व्याकरणांशाः के सन्ति? चिच्चन् प्रयोगः। पुनः चिच्चन् प्रयोगः कदा वर्तते? चिच्चन् प्रयोगः कदा वर्तते? वदतु। कः वदति? सरस्वती महोदय, भवती वदतु। कर्ता अहं निश्चयं नास्ति चेत् then we use like somewhere someone. Okay, like explain in English, no problem. Yeah, whenever we are not sure who has which place or who has done it,
and then we use that चिच्चन प्रयोग like चिच्चन प्रत्यय yeah. अस्ति तर्हि someone did this, or someone was living there, someone was going there, like that. यदा निश्चितता नास्ति अनिश्चिता अस्ति चेत् तस्य प्रयोगः भवति। एकं वाक्यं करोतु, चित् इति उपयुज्य चित् प्रयोगः। कश्चन ग्रामे एकः वणिक् आसीत्। कश्चन ग्रामे, एकनिमिष, योग्यमस्ति वा? कश्चन ग्रामः कश्चन ग्रामे किम्? एकः वणिकः क्षम्यताम्, एकः वणिकः अस्ति किम्? अस्ति। योग्यमस्ति वा एतद् वाक्यं? कश्चन ग्रामे, बिकास् सप्तमी विभक्ति कस्मिंश्चित्। कश्चन ग्रामः नदीतीरे अस्ति। वणिकः नास्ति, वणिक्, रैट्? प्रथमा विभक्ति वणिज् प्रातिपदिकं वणिक् इति अस्ति। वणिक् वणिजौ वणिजः इति भवति। तर्हि चित् चन्, अत्र चन् प्रयोगः अस्ति। अत्र चित् अस्ति चेत् किं भवति सरस्वती महोदय? कश्चित् ग्रामः नदीतीरे अस्ति इति भवति। Then it will be if I have to say the previous sentence, कस्मिंश्चित् ग्रामे एकः वणिक् अस्ति। कस्मिंश्चित् कस्मिंश्चित् महोदय न नास्ति। अनुस्वारः अनन्तरं शकारः कस्मिंश्चित्। शकार भवति, रैट्? शकार चकार महोदय। चित् कस्मिंश्चित् ग्रामे यत्किमपि एकः। अत्र कुत्र कुत्र वर्तते? किम् इति प्रातिपदिकमस्ति, तस्य पुल्लिङ्गे किं भवति? कः। स्त्रीलिङ्गे किं भवति? का। अनन्तरं नपुंसकलिङ्गे भवति किम्। अत्र कः, कौ, के, अत्र रूपाणि कथं सन्ति? कः, कौ, के, कम, कौ, कान्, केन, काभ्यां, कैः। कस्मै, काभ्यां, केभ्यः। कस्मात्, काभ्यां, केभ्यः। कस्य, कयोः, रामाण, केशां, ओके, रैट, ओके। कस्मिन्, कयोः, केषु।
अत्र सर्वत्र यदा यदा योजयामः चेत् किं भवति? कश्चित्, कौश्चित्, कश्चित् केचित्, केचित्, कौचित् कौचित्, क्षम्यतां, कौचित्। कौश्चित् न कौचित्, केचित्। कश्चित् बालकः पाठशालां गच्छति, कौचित् बालकौ पाठशालां गच्छतः, केचित् बालकाः पाठशालां गच्छन्ति। अहं बालकं पश्यामि, तत्र द्वितीया विभक्तौ प्रथमवचने अस्ति, तत्र किं भवति? अहं कञ्चित् बालकं पश्यामि। कञ्चित् बालकं पश्यामि, पश्यामि। अहं बालकौ पश्यामि, तथैव भवति। अहं कौचित् बालकौ पश्यामि, पश्यामि। अहं बालकान् पश्यामि, अहं काञ्चित् कांश्चित् बालकान्। अत्र नकारस्य नकारः will become अनुस्वार, then shakara। अहं कांश्चित् बालकान् पश्यामि, अहं बालकेन सह गच्छामि, केनचित् बालकेन सह, केनचित् अहं केनचित् बालकेन सह गच्छामि, अहं बालकाभ्यां गच्छामि, काभ्याञ्चित् अहं काभ्याञ्चित् बालकाभ्यां सह गच्छामि। बालकैः सह गच्छामि किं भवति? कैश्चित् कैश्चित्, तत्र विसर्गस्य शकारः भवति। कैश्चित् अहं बालकैः सह गच्छामि। अहं बालकाय मोदकं ददामि, अहं कस्मैचित् बालकाय मोदकं ददामि। कस्मैचित् बालकाय मोदकं ददामि। अर्चकः भक्तेभ्यः प्रसादं ददाति। कार्तिक महोदय। अर्चकः ददाति वा? अर्चकः भक्तेभ्यः मोदकं ददाति। के अर्चकः केभ्यश्चित् भक्तेभ्यः प्रसादं ददाति। कस्मात्, अत्र कस्मात् उपयुज्य करोतु। कस्मात् किं भवति? अर्चकः कस्माच्चित् धनिकात् उपहारं स्वीकरोति। उत्तमं। केभ्यः, पंचमी बहुवचने। केभ्यश्चित्, अस्तु। जनाः केभ्यश्चित् राजे धनिकेभ्यः धनं स्वीकुर्वन्ति। कस्य कस्यचित्, कयोः कयोश्चित्, कयोश्चित् इति अस्ति चेत् कथं भवति? बालकयोः गृहं अत्र अस्ति, बालकयोः गृहं अत्र अस्ति। कयोश्चित् बालकयोः गृहम् अत्र अस्ति। केषां बालकानां किं भवति? केषां बालकानां सः उत्तमम्। केषाञ्चित् खलु? केषाञ्चित् बालकानां वसतिगृहः अत्र अस्ति। वा केषाञ्चित् बालकानां रमेशः उत्तमः इति भवति। कस्मिंश्चित् जातः, कयोश्चित्, केषुचित् बालकेषु रमेशः उत्तमः महोदय इति अपि योग्यं। केषाञ्चित् बालकानां रमेशः उत्तमः इति अपि योग्यमस्ति। तत्र षष्ठी सप्तमी, तत्र षष्ठी वा सप्तमी वा? काम के काः, कया
काभ्यः काभिः अत्र किं कस्यै कस्यैकाभ्यां काभ्यः काभ्यः ये काभ्यः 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 कस्य याः याः काभ्यां काभ्यः काभ्यां काभ्यः कस्याः कस्याः तस्याः कयोः तयोः कासु आसां कासां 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 कस्यां कयोः कस्यां कासु कयोः कासु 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 अत्र कासु कासुचित् कासुचित् किं भवति कासुचित् महिलासु कासुचित् महिलासु धनं धनानि धनानि सन्ति तथा न भवति खलु धनानि किं कासुचित् महिलासु महिलासु मम विश्वासः अस्ति कासुचित् महिलासु मम विश्वासः अस्ति कासुचित् महिलासु रोहिणी उत्तमा वा श्रेष्ठा वा अत्र अस्ति वा कुत्रापि क्लेशः कस्याः कासां काभ्यः सर्वं सरलमेव अस्ति खलु कस्यै अत्र कुत्रापि नास्ति चन अपि तथैव कश्चन किल केचन समानमेव किल काचन महिला पाठशालां गच्छति काश्चन महिलाः पाठशालां गच्छन्ति अर्थं समानमेव किल अर्थ समानमेव अस्ति चिच्चन् प्रयोगे कर्मणि प्रयोगः अत्र अस्ति वा तत्र कथं रूपं कथम् अस्ति कर्मणि प्रयोगः कर्मणि प्रयोगः तत्र विशेषः कः कर्ता तृतीया विभक्ति भविष्यति तत्र द्वितीया विभक्तेः प्रथमा विभक्तेः भवितुमर्हति कर्तृपदस्य तृतीया विभक्ति कर्मपदस्य द्वितीया प्रथमा विभक्ति इतोपि किं विशेष अस्ति कर्मणि प्रयोग इत्युक्ते किम् कर्मणि कर्म इति योग्यं परञ्च विशेषः तत्र किं कर्म प्रधानम् अस्ति कर्मप्रधानम् अस्ति कर्मपदम् अनुसरति क्रियापदं कर्मपदम् अनुसरति उत्तमं तत्र कर्मप्रधानम् अस्ति क्रियापदं कर्मपदम् अनुसरति and it sounds like atmanepadi paठ्यते योग्यं तर्हि कर्मपदम् अनुसरति इत्युक्ते किं कर्मपदस्य वचनं कर्मपदस्य वचनम् अनुसरति अनन्तरं किं अधुना एकः इति स्वीकुर्मः बालकः पाठं पठति अस्य एतत् वाक्यं कस्मिन् प्रयोगे अस्ति कर्तरि प्रयोगे कर्मणि प्रयोगे कथं भवति बालकेन पाठः पठ्यते पठ्यते अत्र पठ्यते इति रूपं कथं सिद्धम् पठ इति यकारः आगच्छति अनन्तरम् आत्मनेपदी रूपस्य प्रत्ययः अत्र भवति पठ्यते पठ्यते खाद्यते खाद्यते लिख्यते लिख्यते तथा भवति पठ्यते तर्हि अधुना अहम् एकं क्रियापदं वदामि भवन्तः तस्य कर्मण्यन्तं रूपं वदन्तु गच्छति अस्ति चेत् किं भवति
गम्यते गम्यते गम्यते। बालकः पाठशालां गच्छति। बालकेन शाला गम्यते बालकेन पाठशाला गम्यते। बालकः पाठशालाः गच्छति। बालकेन बालकाः वा बालकः वा बालकः पाठशालाः गच्छति। बालकेन पाठशालाः गम्यन्ते गम्यन्ते। गम्यन्ते। तर्हि कर्मपदस्य तत्र बहुवचने अस्ति कर्मपदम्, अतः क्रियापदं पाठशालाः क्रियापदमपि बहुवचने भवति। तर्हि गच्छति गम्यते। अनन्तरं खादति सरस्वती महोदय। खाद्यते खाद्यते। खाद्यते। लिखति जयप्रदा महोदय। लिखति अस्ति चेत् लिख्यते। लिख्यते खलु। पिबति अस्ति चेत् जया महोदय, your voice is not heard. न श्रूयते। न श्रूयते। हाँ। तर्हि पठ अस्ति चेत् पठ्यते। अग्रे खाद अस्ति चेत् खाद्यते। लिख अस्ति चेत् लिख्यते। पा धातु अस्ति, पिबति इति आदेश अस्ति। अत्र किं भवति? पीयते। पीयते। दा धातु अस्ति चेत् किं भवति? दीयते दीयते। दीयते। स्था धातु अस्ति चेत् किं भवति? स्थीयते। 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 अनन्तरं गीयते हाँ, जी धातु अस्ति चेत् जीयते। जीयते जीयते। जीवति इति अस्ति। गीयते गीयते हाँ, गा धातु अस्ति। हाँ, गई धातु अस्ति, गा आदेशः अस्ति, गीयते इति रूपम् आगच्छति। गीयते। अनन्तरं कृ धातु अस्ति चेत् क्रियते। कृ अस्ति चेत् क्रियते। नी धातु नीयते। हाँ, नी धातु नीयते। नीयते। इतोपि विशेषः अस्ति वा कुत्र? अनन्तरं वदति। वद धातु अस्ति चेत् उच्यते उच्यते उद्यते। उद्यते। महोदय जी धातु ज्ञायते। हाँ, ज्ञा ज्ञायते। वद धातु उद्यते वा उच्यते वा महोदय? अनन्तरं वच् इति धातु अस्ति। वच् अत्र अस्ति उच्यते। उच्यते वच् उच्यते उच्यते। अनन्तरं वह धातु अस्ति। वहति। अत्र वकारस्य उकारः भवति, अत्र ऊह्यते इति भवति। ऊह्यते। ऊह्यते। अनन्तरं भारवाहकः भारं वहति। भारवाहकेन भारः ऊह्यते। वसति। वस् धातु अस्ति। वसति। वस् अत्र किं भवति? उष्यते। उष्यते। श्रु धातु श्रूयते। शृणोति। श्रु धातु ऊह्यते। कथं भवति? श्रूयते। श्रूयते। एतानि रूपाणि अस्ति सन्ति। रा धातु रम्यते। किं भवति? क धातु रा धातु रा धातु रम्यते।
रा धातुः अस्ति वा? र रम् महोदय रम् रम्यते रम् रम्यते रम् रम् रम्यते। क्रीणाति क्रीणाति क्रियते राइट क्रियते क्रियते। इतोपि महोदय if the sentence is like बालकः क्रीणं बालकः भजनं करोति। बालकः भजनं करोति। How will it be in बालकेन भजनं क्रियते? Oh, bhajanam will be bhajanam. Because it is napunsaklinga खलु भजनं। Yeah. बालकः भजनं क्रियते। बालकेन भजनं क्रियते, क्षम्यतां, बालकेन भजनं, बालकेन काव्यं क्रियते, बालकेन पुस्तकं क्रीयते इति भवति। तर्हि एतानि रूपाणि कस्मिन् लकारे सन्ति? लट् लकारे सन्ति खलु, लट् लकारे। अग्रे लट् लकारात् परम् अनन्तरं किमस्ति? लङ् लकार। अत्र लङ् लकारे किं भवति? अपीयत। एकः प्रश्नः अस्ति। वद, पृच्छतु। गम् धातु becomes gamanam, right? Then what is the rule? How does it happen? Like shru dhatu becomes shravanam, khadanam. कृत् प्रत्ययः Krit pratyaya. There are many varieties of krit pratyaya. One of them will I think it's good. गम गच्छ। किम? गम गच्छति गम्यते। गम। How does it form? That is my question. तस्याः प्रश्न सुबन्त कदा भविष्यति? How to make gam gamanam? How does it? How if I take a verb, how should I make that krudanta form? That is Bhajati becomes bhajanam. What is the rule? तत्र वस्तुतः ल्युट् प्रत्ययः अस्ति। ल्युट् प्रत्ययः अस्ति। ल्युट् प्रत्ययः। ल्युट् प्रत्ययः अत्र क्रियायाः बोधनं करोति, क्रिया बोधयति, क्रियां बोधयति। यदा खाद अस्ति, खाद इति धातु अस्ति, खाद, तर्हि अत्र श्रूयते, किं श्रूयते? अनम इति श्रूयते। अनम, अनम इति श्रूयते। अनम नित्य नपुंसके लिंगे अस्ति चेत् अत्र किं भवति? खादनम, खादनम, खादनम। अनम इति श्रूयते, खादनम। कृ धातु अस्ति, अनम इति आगच्छति, अनम। अत्र ऋकारः अस्ति, ऋकारात् परम् अर् इति श्रूयते। करणं, करणं, नकारस्य नकारः भवति। अत्र रकारात् परं, रेफात् परं यदा नकारः अस्ति तस्य नकारः भवति। कृ अस्ति चेत् करणं। सरस्वती महोदय एकम् इतोपि धातुं सूचयतु। सूचयतु धातु। पट् is patanam. Yeah, that is easy. पट्, patanam, patanam, पठनम। इतोपि दृश्, किं? कृष्, दृश्, दृश्, दृश् महोदय, दर्शनम। दृश्, दृश्। अत्र किमस्ति? दकारः अस्ति, अनन्तरं ऋकारः अस्ति, अनन्तरं शकारः अस्ति।
अत्र किं भवति? दर्शनम् दर्शनम् दर्शनं दर्शनं। तर्हि अत्र ल्युट् प्रत्ययः अस्ति, तस्य अत्र अनम् इति श्रूयते। धातुभ्यः अनम् इति योजनीयं, तेन ल्युट् प्रत्ययान्तं पदं प्राप्यते अस्माभिः। खादनं, करणं, पठनं, दर्शनं, पतनं, दन्तधावनं, धावनं, वन्दधातु वन्दनं, शोभनं। Snanam, snanam, how does it become? Snati. स्नाति, स्ना इति धातु अस्ति, स्नानम् इति भवति खलु। स्नानं, स्नानं करोति, प्रातःकाले स्नानं करोति। यदि नी धातु भविष्यति चेत् किं भविष्यति महोदय? नी धातु, नयनं, नी अनम्, अत्र गुणः भवति नी नयनं, नयनं। नी अस्ति चेत् न अय अय इति आगच्छति, नयनं नयनं। गी अस्ति, परन्तु नयनं नयनं दृष्टि नेत्रे भविष्यति किल? तदपि भवति सन्दर्भानुसारेण। यदि क्रियाभावसूचनम् अस्ति चेत् नयनं भवति। अत्र अय इति आगच्छति। यदा इकारः अस्ति चेत्, इतोपि एकं स्वीकरोतु, यथा इकारः अस्ति चेत् क्री, क्री अस्ति चेत् किं भवति? क्रयणं, क्रयणं, क्रयणम्। अत्र अय इति श्रूयते। इतोपि इकारः अस्ति, इति सन्धिनियमः किल? ईकारस्य अनन्तरम् अकार, तदनन्तरं गुणसन्धि। तत्र वस्तुतः इकारात् गुणसन्धि इति नास्ति, तत्र क्रिया वर्तते। अत्र अय इति आगच्छति। तर्हि सरस्वती महोदय, भवत्याः प्रश्नस्य उत्तरः अत्र अस्ति। धन्यवादः महोदय। अस्तु। मम प्रत्यय नाम न जानामि। अस्तु, ल्युट् प्रत्ययः अस्ति। ल्युट् ल्युट् प्रत्ययः किं करोति? क्रियायाः बोधनं करोति। खादनं, खादनक्रियायाः बोधनं करोति। पठनं, पठनक्रियायाः बोधनं करोति। भावः जनयति, भावं जनयति। नित्य अनम् एव वा? नित्य नित्य नपुंसकलिङ्गे भवति, नित्यं नित्य अनम् एव। खादनं, क्रयणं, क्रीडनम्। अस्तु। यत्किमपि धातोः अस्ति, यत्किमपि सर्वेभ्यः धातुभ्यः ल्युट् प्रत्ययः भवति। सर्वेभ्यः धातुभ्यः ल्युट् प्रत्ययः अनमेव, अनमेव। परञ्च यदा रफार् रेफः अस्ति वा शकारः अस्ति चेत् नकारस्य णकारः भवति। कर्षति, कर्षणं, कर्षणं, न तु कर्षणं, कर्षणं। गर्जनं, गर्जनम्। अग्रे कः अस्ति अस्माकं बिन्दुः? कर्मणि प्रयोगे लङ् लकारः, अनन्तरं लट् लकारस्य जातः लङ् लकारस्य। अत्र पीयते चेत् अस्ति चेत् अपीयत, अपीयत, अपीयन्त। बालकेन दुग्धं पीयते, बालकेन दुग्धम् अपीयत इति लङ् लकारे भवति। लोट् लकारे अस्ति चेत् लोट् लकारे कर्मणि लोट् लकार पठ इति स्वीकरोतु। पठ्यतां, पठ्यतां, पठ्यतां। बालकः पाठं पठतु। तस्य कर्मणि मध्ये किं भवति? बालकेन पाठः पठ्यताम्, पठ्यतां, पठ्यताम्। बालकेन संस्कृतगीतं श्रूयते। बालकेन गीतं श्रूयताम्। क्षम्यतां, दोषः कृतः। बालकः संस्कृतगीतं शृणोतु। बालकः संस्कृतगीतं
श्रूयताम तर्हि पठ्यताम श्रूयताम गम्यताम अधुना अतिथि आगच्छति तर्हि कर्मणि लोट् लकार कथं प्रयोगः कर्तव्यः राममूर्ति महोदय अतिथि आगच्छति गृहम् आगच्छति कर्मणि लोट् करोतु प्रयोगं कृपया उपविशतु कृपया अहं न कैन यू रिपीट द क्वेश्चन क्वेश्चन इज अतिथि यदा गृहम् आगच्छति वयं वदामः कृपया उपविशतु इति अस्ति कर्तरि लोट् लकारः कर्मणि लोट् लकार कथं भवति कृपया उपविशतु कर्मणि लोट् लकार कृपया कृपया उपविश्यताम् कृपया उपविश्यताम् भवता कृपया उपविशताम् भवता कृपया उपविश्यताम् अनन्तरं कृपया जलं स्वीकरोतु कर्मणि लोट् लकार कथं भवति एतदस्ति कर्तरि लोट् लकार कृपया जलम अधुना अतिथि अस्ति कृपया जलं स्वीकरोतु तर्हि कर्मणि लोट् लकार कथं भवति स्वीक्रियताम् भवता जलं स्वीक्रियताम् स्वीक्रियताम् सो इफ आई से वदतु कर्मणि लोट् लकार कथं भवति वदतु उच्यताम् सम्यक् उच्यताम् इति भवति महोदय वददातु उद्यत इदानीमेव उद्यते परञ्च तत्र अर्थसमानम् अस्ति खलु अतः महोदय स्थीयताम् इत्युक्ते तिष्ठतु स्थीयताम् तिष्ठतु कृपया तत्र एव तिष्ठतु कृपया तत्र एव स्थीयताम् अखिला महोदय स्पष्टमस्ति वा कर्मणि लोट् लकार आं महोदय कृपया एकं वाक्यम् उच्यताम् भवता कृपया एकः वाक्यः उच्यताम् एकं वाक्यम् उच्यताम् एकं वाक्यम् उच्यताम् आम् यदा दा धातु अस्ति कृपया अखिला महोदय कृपया संस्कृतपुस्तकं ददातु कृपया संस्कृतपुस्तकं ददातु कर्मणि लोट् लकारे कथं भवति कृपया संस्कृतपुस्तकं दीयताम् कृपया संस्कृतपुस्तकं दीयताम् अस्माकं समारोपकार्यक्रमः भविष्यति इति चिन्तयतु फेब्रुवरी मासे भवती कृपया संस्कृतगीतं गायतु भवत्या संस्कृतगीतं गीयताम् कर्मणि लोट् लकारः इतोपि कः अंशः अस्ति कर्मणि लोट् लकारः अनन्तरं प्रत्ययः इत्युक्ते कथं भवति तत्र भविष्यत्काले किं भविष्यति महोदय भविष्यत्काले किं भवति कर्मणि मध्ये खलु कर्मणि करिष्यते बालकेन काव्यं करिष्यते तत्र केवलं प्रत्ययः तत्र तकारः इत्युक्ते गायति गास्यति अस्ति खलु गास्यते तावदेव गास्यते बालकेन संस्कृतगीतं अखिला महोदया संस्कृतगीतं गास्यते समारोपकार्यक्रमे गास्यते इति गास्यते will be sung by her the song will be अखिला महोदया संस्कृतगीतं गास्यते
क्त प्रत्ययः, त प्रत्ययः कथम् अस्ति, किम् अस्ति त प्रत्ययस्य विशेषः, अधुना कः वक्तुं शक्यते? क्त प्रत्ययः तत्र भूतकालप्रयोगः भविष्यति प्रथमतः। तत्र सुबन्त भविष्यति, सुबन्तरूपं भविष्यति त प्रत्यय। धातोः अनन्तरं त ता अथवा तम् आगमिष्यति। कर्मणि प्रयोगे भविष्यति। कृदन्तः अस्ति। कृदन्तः इत्युक्ते किं? कृत् अन्तः यस्य सः कृदन्तः। अत्र मूलतः किम् अस्ति? धातुः अस्ति। अत्र योजना का अस्ति? योजना का अस्ति प्रातिपदिकं, प्रातिपदिकम् अनन्तरं प्रत्ययः, प्रत्ययः अनन्तरं किमस्ति? धातुः, धातुः अनन्तरं प्रत्ययः, प्रत्ययः अनन्तरं प्रत्ययः। प्रातिपदिकं प्रत्ययः अस्ति चेत् किं भवति? अत्र नामपदं, नामपदं सुबन्तं, नामपदं पदं वा सुबन्तं, सुबन्तं। धातुः अस्ति अनन्तरं प्रत्ययः अस्ति, अत्र किं भवति? क्रियापदं स्लैश तिङन्तं, क्रियापदं, क्रियापदं, क्रियापदं वा तिङन्तं, तिङन्तं, तिङन्तं। अधुना तिङन्तं न महोदय, तिङन्तं ग नास्ति तत्र। तिङन्तं धातुः अनन्तरं अधुना एतत् स्वीकुर्मः। धातुः प्रत्ययः। अत्र संस्कृतभाषायां नैके प्रत्ययाः सन्ति। तेषु एकः अस्ति कृत् प्रत्ययः। कृत् अन्तः यस्य अत्र कृदन्तः, कृदन्तः, कृदन्तः। एतेषु प्रायशः 150 प्रत्ययाः सन्ति। तेषु एकः प्रत्ययः अस्ति कृत् प्रत्ययः, क्षम्यतां क्त प्रत्ययः। अत्र क्त प्रत्ययः इति अस्ति। क्त प्रत्ययः अस्ति। तर्हि अत्र किं भवति? एकं धातुं स्वीकरोतु। पठ इति अस्ति। पठ इति धातुः। अत्र क्त प्रत्ययः योजनीयः। अत्र किं भवति? पठत, पठत, पठितः, अत्र इकारः आगच्छति। इकारः क्त इत्युक्ते तत्र केवलं त अवशिष्यते। अत्र पठितः, पठितः, पठिता, पठितं। पुनः अत्र किं भवति? पठितः, पठिता, पठितं। महोदय, धातु कृत् प्रत्ययस्य योजनेन प्रातिपदिकमेव भवति खलु, अनन्तरमेव सुबन्तं। आमामाम्, अत्र वस्तुतः अत्र सुबन्तम् अस्ति। प्रथमं प्रातिपदिकम्, अनन्तरं सुप्रत्ययस्य योजनेन सुबन्तं भवति। तर्हि प्रातिपदिकं किं भवति? अत्र पठित, पठित इति प्रातिपदिकं भवति। पठितः इति तस्य पुल्लिङ्गे रूपं भवति। पठिता इति स्त्रीलिङ्गे, पठितम् इति नपुंसकलिङ्गे भवति। प्रातिपदिकं भवति, सत्यमस्ति। प्रातिपदिकमेव प्राप्यते तत्र। पठित, तदनन्तरं पठितः, पठिता, पठितम्।
तर्हि त प्रत्यय कस्य भावं जनयति? भूतकालस्य भावं जनयति। कस्मिन् प्रयोगे? कर्मणि। कर्मणि प्रयोगे। कर्मणि। बालकः पाठं पठितवान्। बालकेन पाठः पठितः। बालकः श्लोकं पठितवान्। बालकेन श्लोकः पठितः। बालकेन श्लोकः पठितः। बालकः काव्यं पठितवान्। बालकेन काव्यं पठितः। काव्यं पठितं। काव्यं पठितं। पठितं। बालकेन काव्यं पठितं। बालकः कवितां पठितवान्। बालकेन कविता पठिता। बालकेन कविता पठिता। अवगच्छन्ति वा सर्वे? कर्मपदम् So ta pratyaya is a kridanta, which is a subantam asti khalu. Parantu ek shloke, why is it considered like a kriya padam? Like the usage is grammatically, it is a kridanta which comes under subanta, namapadam, but its usage is, and so therefore it is divided into 7 into 3 vibhaktis. Parantu when it is used in, like when we did, I think, one anvaya krama, it almost forms like a sentence, like a sub kriya padam. Is this question making sense? Yeah. So what you are saying is तत्र अध्यार्थव्यम् अस्ति। इत्युक्ते बालकेन पाठः पठितः, पठितः आसीत् वा पठितः अस्ति इति अस्ति। Okay. धन्यवादः। बालकेन, अधुना बालकः पाठान् पठितवान्। बालकः पाठान् पठितवान्। त प्रत्ययं योजयतु। अनम्यूट करोतु। बालकेन पाठाः पठिताः। बालकेन पाठाः पठिताः। बालकः काव्यानि पठितवान्। बालकेन काव्यानि, नपुंसकलिङ्गं, काव्यानि पठितानि। अहं कार्याणि कृतवान्। मया कार्याणि कृतानि। कृतवान्, कृतः, कृतानि, कृतानि। Does this make sense? स्पष्टम् अस्ति वा अखिला महोदय? महिला, अखिला महोदय, महिला शाटिकाः क्रीतवती। महिलया शाटिकाः क्रीताः। महिला शाकानि क्रीतवती। महिलया शाकानि क्रीतानि। उत्तमम्। महिला स्यूतान् क्रीतवती। महिलया स्यूताः क्रीताः। उत्तमम्। तथैव भवति। तर्हि त प्रत्ययः अस्ति। भावे प्रयोग कदा भवति? भावे प्रयोग यदा क्रियापद तत्र कर्मपदं नास्ति चेत् भावे प्रयोग। कर्मपदं नास्ति, अनन्तरम् अकर्मकः धातवः सन्ति। अकर्मकः धातुः अस्ति चेत् तत्र भावे प्रयोग भवति। भावे प्रयोग। अकर्मक धातवः के सन्ति? भू धातु अस्ति वा? भू, हसति, तिष्ठति, असति, तिष्ठति, उपविशति। उपविशति।
विकसति उत्तमं विकसति पतति पतति उत्तमं मिलति अपि वा महोदय मिलति तिष्ठति हाँ एकनिमेषः तिष्ठति धावति मिलति हाँ वसति धावति हाँ वसति धावति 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 तरति हाँ तरति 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 इति अस्ति वा अकर् like swimming. नदीं तरति अस्ति नदीं तरति अस्ति खलु Okay. क्रीडति अस्ति वा पीडति क्रीडति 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 स्वपिति स्वपीति तत्र क्रीडां क्रीडति इति नास्ति वा महोदय क्रीडां क्रीडति कन्दुकेन क्रीडति इति भवति खलु क्रीडा एकनिमेषः अत्र क्रीडति नास्ति महोदय अकर्मकः एव महोदय क्रीडति क्रीडति इति अकर्मकः अस्ति खलु आं महोदय अकर्मकः अस्ति क्रीडां क्रीडति इति यदि फुट्बाल् क्रीडति तादृशम् तथा अस्ति भवति चेत् खलु कथं वदामः तथा क्रीडां क्रीडति इति उच्यते परन्तु क्रीडति इति अकर्मकः अस्ति किञ्चित् दृष्ट्वा वक्ष्यामि अधुना क्रीडति कन्दुकं क्रीडति कन्दुकेन क्रीडति इति अपि भवितुमर्हति अस्तु अत्र क्वश्चन् मार्क् इति स्थापयामः सोपीति अनन्तरं रोदिति अस्ति वा आं महोदय रोदिति इतोपि नृत्यति नृत्यति उत्तमं नृत्यति एते सर्वे अकर्मक धातु अकर्मकाः धातवः तर्हि इति भू इत्युक्ते भवति इति लिखामः भवति हसति हसति अत्र कर्मपदं न भवति बालकः अस्ति वा भवति अस्य कर्म भावे प्रयोग किं भवति अत्र कर्मपदं नास्ति खलु बालकः अस्ति अत्र भावे प्रयोगे किं भवति बालकेन भूयते भूयते बालकेन भूयते बालकः हसति बालकः हसति अत्र किं भवति बालकेन हस्यते हस्यते उपविश्यते विकसति इत्युक्ते तस्य कर्मणि प्रयोगं किं भवति रूपं फलेन पुष्पेण पुष्पेण विकस्यते पुष्पेण विकस्यते पुष्पेण विकस्यते बालकः रोदिति वा शिशुः शिशुः स्वीकरोतु शिशुः रोदिति शिशुना रुद्यते किं भवति अत्र शिशुना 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 रुद्यते रुद्यते शिशुना रुद्यते रुद्यते किमर्थं रुद् इति धातु अस्ति खलु रुद् इति धातु अस्ति अतः रुद्यते अधुना इतोपि एकं मोदते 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 स्वीकरोतु मोदते अत्र धातु किम् अस्ति मुद् अस्ति मुद्यते मुद्यते
महोदय यदि पलायते आगच्छति चेत् तत्र कथं भवति तदपि अकर्मकः एव। पलायते पलायते किं भवति तत्र पलायते एव वा? पलायते हाँ तथैव भवति पलायते समानं रूपं पलायते। वन्दते वन्दते अत्र किं भवति? वन्द्यते वन्द्यते सूक्ष्मः भेदः अस्ति वन्द्यते वन्द्यते। तत्र निज् प्रयोग पठधातोः निज् प्रयोगात् पाठयति भविष्यति महोदय। पाठ इति भविष्यति। अत्र किं भवति? पाठ इति पाठ्यते पाठ्यते शिक्षकेण पाठः पाठ्यते पाठ्यते। अग्रे मह्यं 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 संस्कृतं रोचते रोचते। अस्य कर्मणि कथं भवति? मया संस्कृतं रुच्यते रुच्यते मया संस्कृतं रुच्यते संस्कृतं किं भवति? रुच्यते रुच्यते न महोदय अत्र मह्यमेव भवति न तु मह्यमेव मह्यं मह्यं संस्कृतं रुच्यते। अधुना इतोपि एकं कुर्मः। तुभ्यं तुभ्यं क्रीडां रोचते। तुभ्यं शाटिका शाटिका रोचते वा इति प्रश्नः मया कृतः। तुभ्यं शाटिका रोचते वा? अत्र किं भवति? तुभ्यं शाटिका रुच्यते। तुभ्यं So we made a mistake here. अत्र संस्कृतेन इति भवति। तुभ्यं शाटिकया रुच्यते वा? शाटिका रोचते शाटिकया रुच्यते। संस्कृतं रोचते संस्कृतेन रुच्यते। तुभ्यं तत्र किञ्चित् ट्रान्स्लेशन् कर्तुं शक्नोति वा? तत्र संस्कृतेन रुच्यते इति सम्यक् न अवगन्तुं शक्नोमि। तत्र भावे प्रयोगे वस्तुतः सर्वत्र तत्र अनुवादे कष्टकरं भवति अनुवादं। तत्र कर्मपदं नास्ति संस्कृतेन रुच्यते इति तु तत्र मह्यमेव भवति वा? तत्र वस्तुतः तत्र मह्यम् इति कर्तृपदं नास्ति अतः मह्यं तथैव भवति। शाटिका इति कर्ता अस्ति तत्र कर्तापदं कर्तृपदम् अतः शाटिकया रुच्यते। सुकन्या महोदय योग्यमस्ति वा? आम् इति चिन्तयामि महोदय। योग्यमिति चिन्तयामि। पश्यतु शाटिका रोचते शाटिकाः रोचन्ते इति भवति खलु? आं महोदय। अतः शाटिका कर्तृपदं तथा भवति। कर्तृपदम् इति अवगतं परन्तु तत्र मह्यमेव भवति वा तदेव? मह्यमेव भवति। मह्यमेव आम् परिवर्तनं नास्ति मह्यमेव भवति। शाटिकया रुच्यते। अस्तु तर्हि Is that because rodati should be with chaturthi vibhakti?
I mean, Rochate. rochate, Yeah. not rodati. Rochate should be chaturthi vibhakti. So yeah, उपपद विभक्ति अस्ति तत्र. Yes, that is correct. तुभ्यं मह्यं भवता भवता शाटिका वा भवत्या शाटिका रोचते वा भवत्या शाटिकया रुच्यते वा इति भवति. अस्य आङ्ग्लभाषायाम् अनुवादनं कथं भवति इति अहं किञ्चित् तत्र इम्पर्सनल वॉइस आङ्ग्लभाषायां नास्ति खलु भावे प्रयोगः भावे प्रयोगे there is no impersonal voice in English. बालकः बालकेन भूयते तत्र कथं वा आङ्ग्लभाषायां तत्र किमपि तु the existence is by the boy तादृशं वक्तुं शक्नुमः परन्तु रुच्यते उपयुज्य तादृशं I cannot make sense of it. किञ्चिदपि न कर्तुं शक्नोमि तदेव. So he is liked or something like that. The boy likes chocolate. The chocolate is liked by the boy. So तत्र रोचते तादृशमेव अस्ति किल बालकाय चाकलेहः रोचते एव अस्ति. It is already sounds like कर्मणि प्रयोगः. So when you make it रुच्यते कथं भवति इति सम्यक् न अवगन्तुं शक्नोमि तत्र. is it in any other language? Indian language? Indian language. You can try Tamil or Kannada. Is it there? न महोदय. न प्रायशः नास्ति. न. अस्तु तर्हि एतदस्त कर्मणि मध्ये भावे प्रयोगः इतोपि किमस्ति अस्माकं भावे प्रयोगे अनन्तरं कन्नड भविष्यति महोदय. Kannada we can do it. Oh, Kannada you can do it. ನಿಮಗೆ ಈ ಸ್ವೀಟ್ ಇಷ್ಟ ಆಗತ್ತೆ. रोचते is ಇಷ್ಟ ಆಗತ್ತೆ is ಸಮಾನಂ. ನಿಮಗೆ is the chaturthi vibhakti can come. ನಿಮಗೆ ಈ ಸ್ವೀಟ್ ಇಂದ ಸ್ವೀಟ್ ಇಂದ it can be done ಮಹೋದಯ. गीता महोदय किं वदिष्यति? महोदय आं कार्तिक महोदय कन्नड भाषायां तु भवितुम् अर्हति. ನಿಮ್ಮಿಂದ ಈ ಸ್ವೀಟ್ ಇಷ್ಟಪಡಲ್ಪಡುತ್ತದೆ. ಇಷ್ಟಪಡಲ್ಪಡುತ್ತದೆ. ಹೌದು. Then in Tamil also it should be possible. எனக்கு ஸ்வீட் பிடிச்சது or something like that. But how do you go into the other இஷ்டப்படுகின்றது. Can we do with rochate? Can we do the ta pratyaya mahodaya? रोचते. Then it might make sense. रुचितः वा संस्कृतं रुचितं तादृशम् अस्ति वा? रुच धातु खलु. रोचितः रोचितः इति रोचितं संस्कृतं रोचितं वा? रुच् रुच् तत्र गुणः भवति रोचितः. एकवारं पश्यामः. रोचितः रोचिता इति भविष्यति. संस्कृतं रोचितं. So यदि मह्यं संस्कृतं रोचते तो संस्कृतं रोचितं it will still stay मह्यम् एव वा तत्र? मह्यं will not change. रुचितः महोदय. रूपं रुचितः रुचिता रुचितं. रुचितः रुचिता रुच एव भवति खलु. रुचितवान् खलु रुचितवान्. अत्र उपधायाः उकारः अस्ति तस्य गुणः भवति. उपधा इत्युक्ते पेनल्टिमेट् मध्ये उकारः अस्ति तस्य गुणः भवति रोचते इति भवति. एकवारं पश्यामः. संस्कृतिं प्रिया. रुद् धातु अस्ति रोदितः. मुद् धातु अस्ति मोदितः. तस्य गुणः भवति खलु. अत्रापि तथैव भवति. एकवारं पश्यामः. Because I am also learning that right now. So रुच् इति धातु अस्ति देवनागर्याम्.
रोचते. Hindi also we can do it, I think, Mahodaya. रुचितः. हाँ, रुचितः. Ruchitah. रुचितः. अस्तु, that is correct. रुचितः. हाँ, so it will become Sanskritam ruchitam. Sanskritam ruchitam. That makes Mahyam Sanskritam Ruchitam kind of makes Mahyam Sanskritam Ruchitam kind of makes Mahyam sense. Sanskritam There, ruchitam. sir. Mahyam Sanskritam ruchitam iti bhavati va? Mahyam Very well. Sanskrtena ruchitam iti bhavati va? Yes. How Mahyam will Sam. it become? So ruchitam will always be in Napunsakalinga khalu. Tatra karmapadam nasti khalu. Akarmakam. Mahyam Sanskrtena ruchitam. Mahyam modakena ruchitam. Mahyam dugdena ruchitam iti bhavati khalu. So tatra Ruchitam is the adjective for what then? Because it's always a state of being kila tatra Ruchitam iti. So what is it Tatra defining? karmapadam eva nasti khalu. Balakena To hasitam. Balikaya hasitam. अस्माभिः हसितं सर्वत्र हसितमेव भवति कर्मपदं नास्ति तथैव अत्रापि रुचितं तत्र कर्मपदं नास्ति खलु मह्यं मोदकं रोचते मह्यं मोदकेन रुचितम् इति भवति यथा कवि पूर्वं रुचितं सर्वदा रुचितमेव भविष्यति खलु अवगतम् धन्यवादः So that is ta pratyaya, Mahodaya. हाँ क्त प्रत्यय रुचितम. So if we see akarmak dhatavah tata it will always be hasitam ruditam na roditam asti. यत्र कुत्रापि वा भवतु अत्र पश्यामः पतितं पतति चेत् पतितं पत्रेण पतितं बालकेन पतितं बालिकया पतितं सर्वत्र पतितमेव भवति खलु मह्यं गीतया रुचितम् एव भविष्यति वा मह्यं गीतया रुचितम् तत्र गीता नामका महिला अस्ति खलु न गीता नाम भविष्यति अथवा गीतं यत्किमपि गीतमस्ति चेत् गीतेन भवति खलु गीते अस्तु गीता अस्ति चेत् गीतया इति भवति गीतया अस्तु तत्र गीता नाम्ना यदा महिला अस्ति वा युवती अस्ति चेत् इति योग्यं भवति गीतया somebody in the past अत्र गीता महोदय अस्ति खलु ओ साक्षात् अस्ति गीता पूजारी महोदय सा गीता अस्ति सा गीता नास्ति सा गीता अस्ति था थकार अस्ति तत्र गीता only ओ गीता एव गीता एव I mean, like if you write TA, sometimes it can be pronounced as Gita, right? That is why Gita, THA. THA. तर्हि प्रश्नः कथं भवति तुभ्यं गीतया रुचितं वा इति महोदय रोदिति अपि रुदितः रुदिता रुदितम् ओ रुदितः रुदिता रुदितम् आं महोदय अस्तु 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 तत्र किञ्चित् सम्भ्रमः जातः प्रत्यये न भवति इडागमः अस्तु अस्तु पाठ अथवा पाठेन रुचितं पाठेन रुचितं पाठेन रुचितं स्वप्न महोदय सर्व अवगच्छति वा किं आं महोदय पाठेन एव भविष्यति पाठेन रुचितं तथैव पाठेन रुचितम् कर्मपदं नास्ति अतः तत्र सर्वदा रुचितमेव भवति अस्तु अग्रे गच्छामः अत्र शत्रुप्रत्ययं त्यजामः तव्यत् मध्ये किं भवति पुनः अत्र पठ इति धातु स्वीकुर्मः पठ अनन्तरं तव्यत् पठितव्य इकार आदेश अनन्तरं
तर्हि किं भवति अत्र वस्तुतः पठितव्यत् इति प्रातिपदिकं भवति, तस्य पुल्लिङ्गे रूपं किं भवति? पठितव्यः। पठितव्या पठितव्यम् पठितव्यम् तव्यतनियर। प्रत्यय कस्मिन् प्रयोगे भवति? कर्मणि प्रयोगे भवति। कर्मणि प्रयोगे भवति। एकनिमिषम् आगमिष्यामि महोदय। हाँ, अस्तु। It is only used in Vidiling, right? Karmani Yes, Vidiling. It is the corresponding Vidiling in the Karmani prayog. Kartari prayoge Vidiling asti, Karmani prayoge Tavyatanyar asti. बालकः पाठं पठेत्। बालकः पाठं पठेत्। बालकेन पाठः पठितव्यः। पठितव्यः। बालकः पाठान् पठेत्। बालकेन पाठाः पठितव्याः। बालकः काव्यं पठेत्। बालकेन काव्यं पठितव्यम्। बालकः काव्यानि पठेत्। बालकेन काव्यानि पठितव्यानि इति भवति। पठितव्यानि। तर्हि let us see some forms. पठितः पठितव्यः पठितव्या पठितव्यम्। अनन्तरं सूचयतु। खादति अस्ति चेत् किं भवति? खादितव्यः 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 खादितव्या खादितव्यम्। इतोपि गम गच्छति। गन्तव्यः गन्तव्या गन्तव्यम्। गन्तव्यः गन्तव्या गन्तव्यम्। Mother, can you hear me? Yeah, I can hear you. Please. Okay, sorry. ज्ञादातु ज्ञातव्यं ज्ञातव्यः ज्ञातव्या ज्ञातव्यम्। कार्यकर्ता कार्यकर्ता संस्कृतं जानीयात्। कार्यकर्ता संस्कृतं जानीयात्। कथं भवति कर्मणि प्रयोगे? कार्यकर्त्रा संस्कृतं ज्ञातव्यम्। ज्ञातव्यम्। संस्कृतं ज्ञातव्यम्। उत्तमं। तव्यत् प्रत्ययः अस्ति। अनन्तरं इतोपि कानिचन रूपाणि वदन्तु। अखिल महोदय, तव्यत् प्रत्यय। दातव्य दातव्यः दातव्या दातव्यम्। दातव्यः दातव्या दातव्यम्। कर्तव्यः कर्तव्या कर्तव्यम्। कर्तव्यः कर्तव्या कर्तव्यम्। भोक्तव्यः भोक्तव्या भोक्तव्यम्। भोक्तव्यः भोक्तव्या भोक्तव्यम्। भोक्तव्या तत्र धातु किमस्ति? भुज् धातु अस्ति खलु? भुज्। भोक्तव्यः भोक्तव्या भोक्तव्यम्। रक्ष रक्ष रक्षितव्यः रक्षितव्या रक्षितव्यम्। रक्षितव्या रक्षितव्यम्। रक्षितव्यम्। सैनिकेन सैनिकेन सीमा रक्षितव्या। सैनिकेन देशः रक्षितव्यः। सैनिकेन सैनिकेन समुद्रं रक्षितव्यम्। समुद्रः अस्ति खलु? समुद्रः रक्षितव्यः। आम् महोदय, समुद्रः समुद्रः अस्ति। नपुंसकलिङ्गे कथं भवति? गृहं। संस्कृत सैनिकेन गृहं रक्षितव्यम्। अम्बुदि रक्षितव्यम्। अम्बुदि अम्बुरी अम्बुरी इत्युक्ते अम्बुदि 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 सागरः समुद्रः। तद् नपुंसकलिङ्गं भविष्यति। राइट यस। तर्हि तव्यत् मध्ये दृश् धातु अस्ति चेत् दर्शन् द्रष्टव्यं द्रष्टव्यं
द्रष्टव्यं द्रष्टव्या द्रष्टव्याः द्रष्टव्यः द्रष्टव्या द्रष्टव्या द्रष्टव्य सूर्योदयः द्रष्टव्यः प्रदर्शनी द्रष्टव्या अनन्तरं किं द्रष्टव्यं चित्रपटं द्रष्टव्यं किं वदामः धारावाहिक मालिका द्रष्टव्या अस्माकं दूरदर्शने अस्ति खलु दृष्टव्यम् इति अपि अस्ति वा किमपि अन्य धातु अस्ति वा अन्य किमपि मीनिंग् अस्ति वा द्रष्टव्यम् इति द्र इति अस्ति दृष्टव्यमपि अस्ति वा तत्र दृष्टः दृष्टव्यम् इति एव अस्ति दृष्टव्यं द्रष्टव्यं न वा द्रष्टव्यं पश्यामः एकनिमिषम् are you saying from drishti द्रष्टव्यं खलु द्रष्टव्यमेव द्रष्टव्यं you are saying द्रष्टव्यं no? Is it dra or dr? No, so it is dru drashtav dru eva va dra is it like this? That is what I thought. Drashtavyam. महोदय द्रष्टव्यमेव द्रष्टव्यं दर्शनीयं तो दृश् अपि किमपि अस्ति वा तादृशम् or is it just a pronunciation mistake उच्चारणस्य क्लेशः अस्ति वा तादृशम् Drish, right? The dhatu is drish. दकारः अस्ति ऋकारः अस्ति शकारः अस्ति दृश् धातु अस्ति Mohoday, first one is correct, Mohoday. So this is correct. Yeah, first one is correct, not the drashtavya. That is, the pronunciation differs, Mohoday, but this is atha eva lekhaniya. महोदय दृष्टव्यम् इति नास्ति महोदय द्रष्टव्यमेव अस्तु पश्यामः In fact, Shankara's work goes by dig drish. Dig drish. दृष्टः इति अस्ति या द्रष्टः I'm sorry, I'm very confused here. I confused everybody. Forgive me. चिन्ता नास्ति पश्यामः Dig drish viveka. Anu Mahodaya, that is how we are learning, so don't worry. Yeah. दर्शति दृश्यते दर्शति ओहो दृश्य अत्र अस्ति महोदय दृष्टवती दृष्टवत्. You go from the tvantam to the tavyat kila to drishtva eva to drishtavyam eva karan tadrisham eva kila दृश् अत्र धातु तो दर्शितः. When you go for tavyat, do you take the tvantam and then change it to tavyat pratyah? So like that we do for the patitva patitva tadrishameva पठितव्यं तादृशमेव किल तो दृ इति एव आगच्छति किल द्रा न द्रु अत्र द्रु अस्ति द्रष्टव्यं दृष्टव्यं but I've heard drashtavyam also, so I'm confused as to what is the right usage and where. परिचय पुस्तके द्रष्टव्यमेव अस्ति महोदय पदसंग्रहे अस्ति द्रष्टव्यं दर्शनीयम् इति दृष्टव्यम् इति नास्ति. द्वितीयं रूपं योग्यम् अस्ति खलु? न महोदय. प्रथमं रूपं योग्यम् अस्ति वा? न महोदय. तर्हि कः योग्यः? कुत्रापि न दृष्टवती द्रष्टव्यम् इति. तर्हि योग्यं रूपं किम् अस्ति सुकन्या महोदय? द्रष्टव्यम्. एतादृशं वा? ओ एवं द्रष्टव्यम्. प्रायशः एतद् रूपं सम्यक् नास्ति द्रष्टव्यम् इति एव योग्यम् इति मम चिन्तनम् अस्ति. पश्यामः अत्र स्थापयामः.
Usually the ta pratyaya and the tavyat pratyaya has the same root, so that's where the confusion is for this one. Yatah patitavyam patitah tadrishameva asti kila, parantu for this it's different and I'm not sure the algorithm is changed for some reason. पश्यामः दृश्यते धातु तव्यत् अत्र ध्रु द अनन्तरं ऋकारः अस्ति द क्षम्यतां द अनन्तरम् अर् अनन्तरं तव्यत् द्रष्टव्यमेव भविष्यति द्रष्टव्यम् चिन्तयामः अधुना द्रष्टव्यमिति भाति परन्तु पश्यामः द्रष्टव्यं तर्हि तव्यत् कथं भवति द्रष्टव्यम् अस्तु क्षम्यताम् अधुना अहं न जानामि किञ्चित् दृष्ट्वा तत्र रेफः अस्ति वा ऋकारः अस्ति तद् दृष्ट्वा अहं वक्ष्यामि भगवद्गीते अपि आगमिष्यति भगवद्गीतायामपि आगमिष्यति मया न दृष्टः तत्र क्लेशः नास्ति तत्र क्लेशः नास्ति एव तव्यत् प्रत्ययं तव्यत् प्रत्ययान्तं रूपं कथमस्ति रेफः अस्ति वा ऋकारः अस्ति तत्र एव किञ्चित् क्लेशः अस्ति तर्हि तव्यत् अनन्तरम् इतोपि कानिचन रूपाणि सन्ति वा तव्यत् मध्ये पच् धातु पक्तव्यः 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 अनन्तरं रुच् धातु स्वीकरोतु रुच् धातु किं भवति पृच्छ धातु पृच्छ प्रष्टव्यं प्रष्टितव्यं प्रष्टव्यं प्रथनीयं प्रष्टव्यं प्रथनीयं तत् प्रथनीयम् अनियर् मध्ये अस्ति तव्यदान्तं रूपं किमस्ति प्रष्टव्यं प्रष्टव्यं यदि प्रष्टव्यं भविष्यति चेत् द्रष्टव्यमेव भविष्यति समानमेव प्रष्टव्यं महोदय प्रष्टव्यं पृच्छ धातुः प्रष्टव्यं प्रष्टव्यं इतोपि चिन्तनीयं नहीं तव्यत् मध्ये चिन्तितव्यं चिन्तितव्या इतोपि राममूर्ति महोदय वदतु सुकन्या महोदय मिलति मेलितव्यं मेलनीयं ग्रह धातु ग्रह धातु स्वीकरोतु ग्रहीतव्यः ग्रहीतव्यः ग्रहीतव्या ग्रहीतव्यम् क्रेतव्यः क्रेतव्या क्रेतव्यम् क्रेतव्यः क्रेतव्या क्रेतव्यम् क्रीडितव्यः क्रीडितव्यं क्रीड् धातु क्रीड धातु दातव्यं दातव्यं तु जातं दातव्यं go ahead sorry जप करोतु जपितव्यः नृत्यति नृत्यति नृत् धातु करोतु नर्तितव्यं no becomes na इतोपि तव्यत् रूपं तुमुन् अन्तं तुमुन् इव अतः पश्यति द्रष्टुं थैंक यू धन्यवादः आम् योग्यं
तुमनान्तं रूपाणां तत्र समानमस्ति। समानम्, योग्यम्। आम्। द्रष्टुं द्रष्टव्यम्। द्रष्ट रूपं किं भवति? तव्यतान्तं रूपं द्रष्टव्यम्। द्रष्टव्यं। द्रष्टुं तादृशं प्रष्टुं प्रष्टव्यम्। द्रष्टव्यं। So tumun leads to तव्यत्। tavyat and tvantam leads to the ta pratyah. Avagatam. तवतु Tvantam. तवतु leads to ta. तवतु leads Tavatu. Yes, yes, correct. सुकन्या महोदय, धन्यवादः। योग्यमेव। तुमुन् इतोपि करोतु। सहति सहति करोतु। सह धातु, सहति न सहते आत्मनेपदी अस्ति। सह सहितव्यं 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 सहनीयं। सोढुम् अस्ति वा तत्र? सोढुं महोदय। तर्हि किं भवति? सोढितव्यं। सोढितव्यं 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 तादृशं वहति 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 अस्ति। What does it mean? Soditavyam? सह is to bear, सहति कष्टं Sahati, sahati. Oh, सहते, sahati क्षम्यताम्, it is soditavyam. आत्मनेपदी। सहते कष्टं सहते। वोढितव्यं वा? वोढितव्यं वा सोढव्यं वा? सोढव्यं। सोढव्यं खलु? सह is always a little difficult. सह विकल्पेन भवति इति चिन्तयामि महोदय। सः सहितव्यम् अपि अस्ति, अनन्तरं सोढव्यमपि विकल्पेन भवति। सोढुं न शक्यते इति भविष्यति, परन्तु यदा तव्यतनीयं भविष्यति सहते सहनीय सहितव्य सहनीय सहितव्यः सहितव्या अत्र अस्ति। सोढवान् सोढवान् सहितव्या सहितव्या सहितुं तुमुनन्तं किमस्ति अत्र? तुमुनन्तं सोढुम्। अत्र तुमुनान्तं सोढुम् अस्ति, परञ्च तव्यदस्ति सहितव्यः। तत्र सहितुम् अपि विकल्पमस्ति वा आदौ? विकल्पेन भवति प्रायशः तत्र सोढुम्। तथैव वह धातुः अस्ति चेत् किं भवति? वोढुम् अस्ति खलु? वोढुम् तुमुनान्तं वोढुम्। तर्हि तव्यतान्तं रूपं किं भविष्यति? वोढव्यं। अस्तु, किञ्चित् अभ्यासं कृत्वा वक्ष्यामि। वोढव्यम् अस्ति वा किमस्ति तत्र? असाधारणानि रूपाणि सन्ति, अतः किञ्चित् क्लेशः भवति तत्र। सः धातु सहितव्यं न तु सोढव्यं। सहितव्यं। तर्हि तव्यन्तान्तं रूपं कथं भवति प्रिया महोदय? सहितव्यं भवति वा? अहं सोढव्य चिन्तयामि, दोषः वा? न जानामि, तत्र क्लेशः अस्ति। सोढव्यः अस्ति वा सहितव्यः अस्ति इति? आरोहति अपि तादृशमेव किल? महोदय वहति वहति तुमुनान्तरूपं वोढुं खलु? वोढुं। तव्यतान्तं रूपं वोढव्यं। वोढव्यम् अस्ति वा? आं महोदय। वोढव्यं। रोहव्यं यथा अनुराध महोदय उक्तवती। रुह इति धातुः अस्ति। रुह रुह आरोढव्यम्। आरोढव्यम्। आरोढव्यम् आरोढव्यम् योग्यम्। आं महोदय, आरोढव्यम्। आरोढव्यम् योग्यमस्ति। परञ्च सः धातु तत्र क्लेशः अस्ति। एकवारं दृष्ट्वा अहं वदिष्यामि अग्रिमे पाठे। तर्हि अन्यर् तथैव अस्ति। अन्यर् मध्ये तत्र केवलं योजनमस्ति। पठ पठनीयं, खाद खादनीयं। खादनीयं। महोदय एकः पूर्वं वयं पठितवन्तः इदानीमेव। तत्र
क्रुद् धातुः तादृशमपि अस्ति किल, यदा चतुर्थी विभक्ति उपयोगं करणीयं उपपदविभक्ति। क्रुद् धातुः अनन्तरं गम् धातुः अपि चतुर्थी विभक्ति उपयुज्य वक्तुं शक्नुमः किल। तो अहं गृहाय गच्छामि, तो तत्र कर्मणि प्रयोगे कथं वदामः? मया गृहाय गम्यते। मया गृहाय गम्यते, तो गृहाय इति तत्र तथैव। परन्तु गृहं तु तत्र यदि अहं गृहं गच्छामि, तो तत्र अहं मया गृहं गम्यते अपि सम्यक् किल। मया गृहं गम्यते, तो गृहं गृहाय द्वयमपि तत्र विकल्पेन भवति। तो तादृशमेव रोचते अपि वा? मह्यं रोचते तादृशं तु मां रोचते अपि भवितुम् अर्हति वा? तत्र विकल्पः नास्ति। तत्र रुच् धातुः अस्ति चेत् तत्र नित्य चतुर्थी विभक्ति एव करणीयम्। आम्, अवगतम्। सर्वदा तत्र तादृशमेव, यतः क्रुध्यति ईर्ष्यति तादृशमपि सर्वदा चतुर्थी एव, यदि कर्मणि रूपेण अपि। उपपद विभक्ति अस्ति तत्र सर्वदा तथैव भवति। तो उपपद विभक्ति मध्ये यदि कर्मणि रूपे अपि तादृशं तदेव। अहं बालकेन सह पाठशालां गच्छामि, मया बालकेन सह पाठशाला गम्यते। तत्र बालकेन सह तथैव खलु, उपपद विभक्ति अस्ति। आम्, अवगतं, धन्यवादः। महोदय, एकवारं द्विकर्मकप्रयोगमपि पुनरावर्तनं कर्तुं शक्यते वा? अग्रिमे वर्गे द्विकर्मकप्रयोगं स्वीकुर्मः, चिन्ता नास्ति। तत्र द्विकर्मकप्रयोगः किञ्चित् तत्र अपि केचन विशेषाः अंशाः सन्ति। तत्र द्विकर्मप्रयोगस्य कर्मणि प्रयोगे कथं वा परिवर्तनं भवति, तत्र कदाचित् तदपि पश्यामः। अस्तु, समापयामः शान्तिमन्त्रेण। कः वदति शान्तिमन्त्रं वा का वदति? वदतु भवान्। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शान्तिः शान्तिः शान्तिः। हरिः ओम श्री गुरुभ्यो नमः। हरिः ओम। धन्यवादः। धन्यवादः सर्वेभ्यः। धन्यवादः। बहवः धन्यवादाः। धन्यवादाः। बहवः धन्यवादाः। शुभ नवरात्रि। शुभ नवरात्रिः। शुभ नवरात्रि।